सदाशिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यंतां वंदे गुरु परंपरां। मन्याः सुर सरस्वती भंडागारस्य रक्षणे पोषणे च तत्पराः भारत मातुः जुग्यतम दायादः व्यासस्य परिवारस्य महामान्याः सदस्याः भवत विधानां विदुषां सख्यात आशीर्वादेन परमेश्वरस्य च करुणया व्यास श्री ज्ञान दीप योजनायाः सप्ततितमं व्याख्यानम् अद्य भविष्यति। महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र पक्षतः आयोजिते अस्मिन् समारोहे भारतस्य बहवः विद्वांसः समागत्य बहून् विदुषः एव व्याख्यानं श्रावितवन्तः। अद्य अस्मिन् क्रमे समागताः सन्ति व्याकरणाः जुब पाणिनी महोदयः इति वक्तुं शक्यते, पीत पातंजल जलाः इमे सुधाकर मिश्र महोदयः तलस्पर्शिन विद्वांसः वाराणसी परंपराया एव इमे दक्षाः सन्ति। आचार्याणां चरणकमले उषित्वा व्याकरण शास्त्रम् अधीत्य किम् अलं बहुना इमे भवन्ति व्याकरण शास्त्र परिवारस्य सदस्या, अर्थात एतेषां आचार्याणां पितृपादाः अपि महान्तः व्याकरणाः। अतः अस्माकं सौभाग्यम् अद्य इमे समागताः सन्ति, अस्माभिः सह संयुक्ताः सन्ति आचार्य हरे कृष्ण सत्पथी महोदयाः। भवन्तः जानन्ति इदानीं न केवलं भारतवर्षे विश्वे ये संस्कृत विद्वांसः संस्कृत निमित्तं कार्यं कुर्वन्ति भारतस्य उन्नते कार्यं कुर्वन्ति तेषु अग्रगण्याः भवन्ति अस्माकं संस्कृत सेवकाः पितृकल्पाः आचार्य हरे कृष्ण सत्पथी महोदयाः। अचिरात् एव समागमिष्यन्ति अपरे पाणिनि तुल्याः अस्माकं सख्यत् गुरवः आचार्य किशोर चंद्र पाढ़ीवर्यः राधा माधव दास महोदयः इमे सर्वे पूर्व कुलपतयः आसन्। आचार्य रघुनाथ पंडा महोदयः समागमिष्यन्ति। अस्माकं बहुत सौभाग्यं यत् प्रायशः भानुवासरे आदित्यः सर्वेषां गुरुणां गुरुः भवति, अतः तस्य वासरे पुनश्च आचार्याणां संस्कृताचार्याणां समवायः कदाचित् अस्माकं प्रयासात् अस्माकं सदिच्छा तः एव सम्भवति। अतः अस्तु अद्य श्रोष्यामः व्याकरणस्य एकां प्राचीन नवीन परंपरा, अर्थात यत्र भाषा विज्ञान दृष्ट्या व्याकरणस्य अध्ययनं भवति, भाषा विज्ञान दृष्ट्या व्याकरणस्य किं महत्त्वं, भाषा विज्ञानस्य किं महत्त्वम्, अनयोः कः अन्तःसंबंधः वर्तते, महान् अयं विषयः। आचार्याः तु तत्र दक्षाः सन्ति, वयं श्रोष्यामः। इदानीम् अहम् अनुरुन्धे आचार्य अस्माकं युवविद्वांसः संयोजकः भवन्ति प्रियवर्द मिश्रपादः, ते कार्यक्रमं प्रारम्भयिष्यन्ति। दुर्गाशरणरथ महोदयाः सन्ति नन्दिगानार्थं, स्वागत भाषणार्थं समागताः सन्ति रायगंज विश्वविद्यालयस्य प्रसिद्धाः शाब्दिकाः प्रशांत कुमार महला महोदय, अन्येपि बहवः विद्वांसः अत्र सन्दृश्यन्ते। कुलदीप कुमार दिल्लीतः सन्ति, अस्माकं सुशांत कुमार राज महोदयाः सन्ति, सत्यनारायण आचार्य वर्याः अपि दृश्यन्ते, अन्येपि बहवः आचार्याः। अस्तु कार्यक्रमं प्रारम्भयन्तु। नारायण महोदयः केरलतः समागताः सन्ति, सर्वेषां सामान्य स्वागत वाक्यम् अहं करोमि, अनन्तरमेव पर्यायतया विधिवद्धतया एव स्वागतं भविष्यति। अस्तु प्रियव्रत महोदयः कार्यक्रमं प्रसारयन्तु। समाहारस्साम्नां प्रतिपदं रचां धाम यजुषां लयः प्रत्युहानां लहरि विततेर् बोध जलधे कथा दर्पक्षुभ्यत् कथ ककुल कोलाहलभवम् हरत्वन्तर्ध्वान्तं हयवदन हेषा हलहलः। नमस्सदसे सदसस्पतये नमो नमः। विदित्वा आनन्दतुन्दिलाः वयं यद् सार्धैकवर्षात् येयं व्याख्यानमाला परम्परा आरब्धा व्यासश्रीपरिवारेण, सेयं व्याख्यानमाला सम्प्रति प्रफुल्लिता दरीदृश्यते। प्रायशः अद्य सप्ततितमम् इदं व्याख्यानम् वैदिक वाङ्मयं दर्शनञ्च आश्रित्य एतावता पञ्चाशत् व्याख्यानानि सम्पन्नानि, ततः व्याकरणशृङ्खला आरब्धा
तत्र च ऊनविंशति व्याख्यानानि एतावता सम्पन्नानि अद्य विंशतितममिदं व्याख्यानम् अस्य कृत्स्नस्य कार्यजातस्य ये आधारभूताः संस्कृतवाङ्मये वटवृक्षसदृशाः आचार्याः अस्माकं मार्गदर्शकाः सकलशास्त्रनिष्णाताः नदीष्णाः आचार्याः प्रोफेसर हरेकृष्णशतपतिवर्याः अस्माकं मार्गदर्शकाः अतः प्रसङ्गेऽस्मिन् तेषां पादपङ्कजयोः प्रणतिततीः विनिवेद्य अद्य व्याख्यातृत्वेन उपस्थिताः सन्ति महान्तः शाब्दिकाः काशीपरम्परायाम् अधीतविद्याः साक्षात् अपर पाणिनितुल्यानाम् आचार्याणां रामयत्नशुक्लपादानां साक्षात् शिष्याः अमी आचार्याः तेषां नाममात्रेणैव तेषां शिष्यसम्पत् कथं भवति इति ज्ञातुं शक्यते तत्तादृशाणाम् आचार्याणाम् अन्तेवासित्वं गृहीत्वा अमी आचार्याः साङ्गोपाङ्गं व्याकरणम् अधीतवन्तः आचार्याः सुधाकरमिश्रमः महोदयाः ते अद्य व्याकरणं किञ्च भाषाविज्ञानम् अनयोः कथम् अन्तःसम्बन्धः वर्तते इति विषयम् आश्रित्य अद्य व्याख्यानम् उपस्थापयिष्यन्ति अतः प्रसङ्गेऽस्मिन् तेभ्यः नमो वाकं प्रशास्य अद्य स्वागतिकत्वेन उपस्थिताः सन्ति अधिकाः अस्मद् अग्रजाः प्रोफेसर प्रशान्तकुमार महलावर्याः तान् च प्रणिपत्य कार्यक्रमस्यास्य संयोजकेभ्यः समन्वयकेभ्यः आचार्येभ्यः बुद्धेश्वर षडङ्गिवर्येभ्यश्च प्रणामाञ्जलिं निवेद्य उपस्थितेभ्यः सकलेभ्योऽपि आचार्येभ्यः तत्तशास्त्र कृतभूरिपरिश्रमेभ्यः आचार्येभ्यः प्रणामाञ्जलिं विनिवेदयन् सम्प्रति वैदिकमङ्गलम् आचरितुम् अहं वैदिकान् आचार्यान् दुर्गाशरण रथवर्यान् अनुरुन्धे यत् वैदिकमङ्गलेन स्वभाविमानम् श्रीगुरुभ्यो नमः हरिः ओम् प्राचीमनुप्रदिशं प्रेहि वेदवानग्नेरग्ने पुरो अग्निर्भवेह विश्वा आशादीद्यानो विभाह्योरजन्नो धेहि द्विपदे चतुष्पदे पृथिव्या अहमुदन्तरिक्षमारूहमन्तरिक्षाद्दिवमारूह दिवो नाकस्य पृष्ठात् स्वर्ज्योतिरगामः स्वर्यन्तो नापेक्ष्यन्त आद्याग्नोरोहन्ति रोदसी यज्ञै ये विश्वतोधारग्नोषु विद्वाग्नोषु विते निरे हरिः ओम् वैदिकं मङ्गलमाचरितवद्भ्यः आचार्येभ्यः रथमहाभागेभ्योऽपि वयम् अत्र माङ्गल्यं दन्तनीमः सम्प्रति उपस्थितानां समेषां विशेषतो अस्माकं सभाध्यक्षाणां संस्कृतवाङ्मयस्य वटवृक्षसदृशानाम् आचार्याणां हरेकृष्णशतपतिपादानां तथैव मुख्यवक्तृत्वेन उपस्थितानां सुधाकरमिश्रपादानाम् अन्येषां च विशिष्टानां विदुषां स्वागतार्थम् अहं स्वागतिकान् आचार्यान् प्रशान्तकुमार महलावर्यान् अनुरुन्धे यत् स्वस्वागतवचनैः सर्वान् आप्लावयन्तु इति आचार्यः महलावर्यः ॐ नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्याम जगन्नाथाय ते नमः। महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र पक्षतः समायोजिते शत ज्ञान दीप व्याख्यानमालायाः अद्य भवति सप्ततितमं व्याख्यानम्। व्याकरण श्रृंखलायाः अद्य भवति विंशतितमं व्याख्यानम्। अत्र चर्चा सत्रस्य सभापतयः किस विश्वविद्यालय संस्कृत विद्यापीठस्य कुलपतिचराः इदानीं भुवनेश्वरे अवस्थितस्य किट विश्वविद्यालयस्य अध्यात्म धर्म विद्या अध्यक्ष अध्ययन केन्द्रस्य अध्यक्षपादाः अस्माकं समेषां गुरवः आचार्याः हरेकृष्ण शतपथी महोदयाः एते भारत मातुः वरपुत्रेषु अन्यतमः सन्ति। जेषां मार्गदर्शनेन अयं कार्यक्रमः प्रचलति।
तेषां गुरुचरणानां चरणकमलयोः प्रणमाञ्जलिं व्याहरामि। व्यासश्रीपरिवार पक्षतः तेषां महोदयानां स्वागतं व्याहरामि। अद्य जे भवन्ति आधारपुरुषाः ते तु समेषाम् अस्माकं परिचिताः। तेषां विषये सूचना प्रदत्ता प्रियव्रतमहोदयेन। ते भवन्ति वस्तुतः व्यासश्रीपरिवारस्य सदस्यभूताः। कोलकाता नगर्याम् अवस्थितस्य श्री सीताराम वैदिक आदर्श संस्कृत संस्कृत महाविद्यालयस्य व्याकरण विभागस्य सहाचार्यः डॉक्टर सुधाकर मिश्र महोदयः। भवन्तः सर्वे श्रुतवन्तः इमे काशी परंपरायां व्याकरणम् अधीतवन्तः। इमे प्रसिद्धाः प्रसिद्धानां वैयाकरणानां रामरत्न शुक्ल महोदयानां शिष्यपादाः सन्ति। बहवः ग्रन्थानां रचयितारः इमे। न केवलं नव्य व्याकरणे तेषाम् अव्याहता गतिः वर्तते, परन्तु इमे भाषा विज्ञाने अपि दक्षाः सन्ति। महदिदं सौभाग्यं ते अद्य अत्र उपस्थिताः सन्ति अस्माभिः सह। ते अद्य संयोजिताः सन्ति व्यासश्री परिवार पक्षतः। तेषां महोदयानां अहम् अत्र स्वागतं करोमि। तेषाम् अद्य आलोच्य विषय वर्तते व्याकरण भाषा विज्ञानयोः अन्तःसम्बन्धः। वयं सर्वे जानीमः व्याकरणं लोकम् अनुवर्तते। लोके ये शब्दाः प्रचलिताः सन्ति तेषां साधुत्वं प्रतिपादनं करोति व्याकरणं। तेषां शब्दानां साधुत्व प्रतिपादनं भवति व्याकरणस्य कार्यम्। मनुष्याः स्वस्व भावाभिव्यक्तये भाषाः व्यवहरन्ति। भावविनिमयस्य माध्यमो भवति भाषा। भाषायाः विज्ञानं भवति भाषा विज्ञानं। भाषायां कथं वैज्ञानिकत्वम् अस्ति अद्य वयं शृणुमः। अतः पुनः एकवारं तान् महोदयान् अत्र अहं स्वागतं करोमि। अत्र स्वागतं व्याहरामि। समग्रे भारतवर्षे अद्वितीय वैयाकरणाः अस्माकं समेषां गुरवः आचार्यान् किशोरचन्द्र पाढी महोदयान्, जे सदैव अस्माकं शुभचिन्तकाः भवन्ति, समीक्षकत्वेन उपस्थाय समीक्षां कुर्वन्ति। अतः तेभ्य महोदयेभ्य अत्र अहं स्वागतं व्याहरामि। स्वागतं करोमि अहं प्रसिद्धान् आलङ्कारिकान्, अस्य कार्यक्रमस्य आयोजकान् बुद्धेश्वर षडङ्गी वर्यान्, ये तु सदैव छात्राणाम् उपकारार्थं कृतसङ्कल्पाः सन्ति। स्वागतं व्याहरामि अस्माकं संयोजकेभ्य प्रियव्रत मिश्र महोदयेभ्य, ये तु युवानः विद्वांसः भवन्ति, प्रसिद्धाः कवयः अपि सन्ति। अत्र उपस्थितेभ्यः सर्वेभ्यः गवेषकेभ्यः अहम् अत्र स्वागतं व्याहरामि। अत्र जेतावत् सर्वे अंशग्रहीतारः संयोजिताः सन्ति तेभ्यः सर्वेभ्यः अहम् अत्र स्वागतं व्याहरामि। विशेषतः अस्माकं श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य कुलपतिचराः राधामाधव दास महोदया अपि अत्र आगमिष्यन्ति, तेषाम् अत्र अहं स्वागतं करोमि। तर्हि सर्वे आगच्छन्तु, वयम् अद्य शृणुम भाषा विज्ञान व्याकरणयोः कः सम्बन्धः। अस्तु, अग्रे चालयितुम् अहं प्रियव्रताय अनुरुन्धे। प्रियव्रत स्वागतिकेभ्यः आचार्येभ्योऽपि वयं स्वागतं व्याहरामः। अस्याः व्याख्यानमालायाः ये आधारपुरुषाः येषां सत्सङ्कल्पेनैव इयं व्याख्यानमाला सार्धैकवर्षात् पूर्वम् आरब्धा। संस्कृतवाङ्मये वटवृक्षसदृशाः विराजमानाः अमि स्वच्छायायां नैकान् शिष्यान् उपाकार्षुः। तत्तादृशाः आचार्याः सर्वतन्त्रस्वतन्त्राः व्याख्यानशूराः आचार्याः अस्माकं समेषामपि प्रेष्ठाः आचार्याः प्रोफेसर हरेकृष्णशतपथिमहाभागाः, ताञ्च अहम् अनुरुन्धे यत् प्रसङ्गेऽस्मिन् आशीर्वादपुरस्सरम् अस्मान् अनुगृह्णन्तु इति। आचार्याः धन्यवादाः। सर्वेभ्यः नमस्काराः। अद्य अस्माकं परमं सौभाग्यं विशिष्टाः
वो विद्वांसः न केवलं व्याकरणशास्त्रे अपितु शास्त्रांतरे सुकृतभूरि परिश्रमाः अस्माकं काशी परंपरायाः जाजुल्यमानाः ज्योतिष्कस्वरूपाः डॉक्टर सुधाकर मिश्र महोदयाः अद्य मुख्य आधार और पुरुष रूपेण योगदानं कुर्वन्ति। अस्य कार्यक्रमस्य समन्वयकाः सर्वेषां कार्यक्रमाणां शास्त्रीय कार्यक्रमाणां एव सूत्रधर स्वरूपाः अस्माकं बुद्धेश्वर षडङ्गी महोदयाः आयुष्मान प्रियव्रत आयुष्मान अस्माकं प्रशांत कुमार महला महोदयः उपस्थिताः बहवः अत्र विद्वांसः क्रमशः योगदानं कुर्वन्ति येषां विषये उल्लेखः अस्ति। अद्य यः विषयः अस्माभिः निर्धारितः जत विषय विशेषज्ञः अपि निर्धारितः उभावपि अस्माकं कृते अतीव गुरुत्वपूर्णो भवतः। सुधाकर मिश्र महोदयानां कृते भवद्भिः सर्वैः इतः पूर्वम् आलोचितम् ते महन्तः विद्वांसः भाषाशास्त्र विशारदाः व्याकरणशास्त्रेऽपि महन्तः विद्वांसः भवन्ति। सम्प्रति महला महोदयैः उक्तं व्याकरणशास्त्रस्य मुख्यं प्रयोजनं किं भवति लोकं मनुवर्तते व्याकरणशास्त्रं यत्र लोके ये ये शब्दाः लोकैः भाषायां व्यवह्रियन्ते तेषां सर्वेषां शब्दानां साधुत्वनिरूपणं व्याकरणस्य कर्तव्यं भवति। तदतिरिच्य अहं चिन्तयामि यत् व्याकरणस्य अन्यदपि एकं महत्त्वपूर्णं योगदानं विद्यते तद् भवति नित्यनूतनशब्दनिर्माणार्थं व्याकरणशास्त्रस्य अपि योगदानम् अभूतपूर्वम्। न केवलं ये शब्दाः विद्यमानाः सन्ति अपि तु व्याकरणशास्त्रेण एवं भूता दिशा अस्माभिः प्रदर्शिता जां दिशाम् आधारीकृत्य वयं क्रमशः अर्थात् धातु कदम्बकम् आश्रित्य प्रत्ययान् आश्रित्य वा विभिन्नानेव तत्र विभिन्नानि उपादानानि आश्रित्य वयं नूतनशब्दानामपि निर्माणं कर्तुं शक्नुमः। भाषा तथा उक्तं भाषा तु भवति साक्षात् सरस्वती अस्माभिः उच्यते ब्रह्मी तु भारती भाषा गिर्भग वाणी सरस्वती। पाणिनि यदा व्याकरणस्य रचनां कृतवान् पाणिनिः एव एकः व्याकरणः यः भाषा विज्ञानं मनसि निधाय व्याकरणशास्त्रं प्रणीतवान्। अतः भाषा शब्दस्य उल्लेखः अष्टाध्याय्यां वारं वारम् एव आगच्छति प्रत्यये भाषायां नित्यम् इत्यादि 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 तत्तु सुधाकरः कथयिष्यति। अतः भाषायां भाष्यते अनया इति भाषा शब्दकदम्बकः सार्थकः शब्दकदम्बकः यथा आप एकं वाक्यं भविष्यति भाषा भविष्यति अस्माकं अन्तःकरणस्य भावस्य विनिवेदनार्थं यः बलिष्ठः माध्यमः भवति सा भाषा। तस्यां प्रसंगे पाणिनिना बहु आलोचनं कृतं न केवलं व्याकरणं व्याकरणं पुनः पाणिनीय शिक्षा तदनन्तरम् उच्चारणं कथं भविष्यति ह्रस्व दीर्घ प्लुतादीनाम् उच्चारणम् उदात्त अनुदात्त स्वरितादीनाम् उच्चारणं व्याकरणं यथा उच्यते विज्ञानं कथं विज्ञानसम्मता यमेव संस्कृतभाषा एका एव भाषा भारतीय भाषा परिवारस्य सर्व प्राचीनतमा भाषा या भाषा भवति विज्ञानसम्मता भाषायाः उद्भवः भाषायाः क्रमविकासः भाषायाः संगठनं भाषायाः रीतिः भाषायाः अग्रगतिः भाषायाः प्रगतिः सर्वमेव भाषा विज्ञान सम्पर्के एव आगच्छति। भाषा तु तत्तु लोकाः एव यथेच्छं वक्तुं शक्नुवन्ति किन्तु तत्र एका लक्ष्मणरेखा विद्यते तस्या लक्ष्मणरेखायाः अभ्यन्तरे कुर्युः नो चेत् व्याकरणशास्त्रस्य वा पाणिनेः आवश्यकता न स्यात् शुद्धतायाः आवश्यकता न स्यात्। अतः व्याकरणशास्त्रस्य शब्द शब्द यदि शब्दाहोऽयं ज्योतिरासंसारं न दीप्यते शब्दं विहाय भाषा नास्ति भाषां विहाय अपि सर्वं विश्वमेव अन्धकारमयं भविष्यति। यमेव भाषा कदाचित्
साक्षात शब्द माध्यमेन कदाचित सांकेतिक भाषा अपि भवितुम् अर्हति। बहुनाम भाषाणाम प्रसंगे बहु कालात् प्रारभ्य अस्माकं भारतवर्षे चर्चा एव कृता। आदिमानवस्य कीदृशी भाषा आसीत्, आदिवासिनां कीदृशी भाषा आसीत्, आदिवासिनां या भाषा आसीत् सा किं आदिभाषा, सा आदिभाषा का भवति, सा किं संस्कृतं भवति। संप्रत्यपि भवन्तः उत्कल प्रदेशे कथम् अन्येषु अपि प्रदेशेषु, हिमाचल प्रदेशे भवतु, कर्नाटक प्रदेशे भवतु, आदिवासी अध्युषितांचलेषु यत्र जनाः वार्तालापं कुर्वन्ति तत्र भाषा वैज्ञानिकाः कथयन्ति यम जा भाषा कथ्यते सा भाषा पाणिनि व्याकरणस्य निकटवर्तिनी एव भाषा भवति। कोरापुट मण्डले एव एका जाति विद्यते वाल्मीकि जाति, तत्र सा जाति तत्र संप्रदायस्य जे जनाः ते यद् भाषा उच्चारयन्ति सा भाषा संस्कृत भाषा इति बहवः भाषा वैज्ञानिकाः प्रमाणयन्ति। अतः पाणिनिः जनानाम् अन्तःकरणे विद्यते, पाणिनिः भारतवर्षस्य न केवलं शब्द परम्परायाम् अपितु भाषा शास्त्र ज्ञान विज्ञान परम्परायाम् पाणिनिः ओतप्रोत रूपेण संपृक्तः जडितः एव विद्यते। पाणिनिं विहाय समग्रं विश्वमेव अन्धकाराच्छन्नं भविष्यति। सः नमः पाणिनये तस्मै येन रुद्रप्रसादतः आदौ व्याकरणं प्रोक्तम् अनु जाम्बवती जयम्। जाम्बवती जयम् एव भाषा भवति, केवलं व्याकरणं प्राक्टिकल् वा व्याकरणम् इति उक्त्वा यदि सः निरवः अथवा निश्चलः भविष्यात् तर्हि भाषायाः तादृशी प्रगतिः तादृशः प्रचारः नैव अभविष्यात्। अतः भाषायाः परिवर्तनं भवति, परिवर्तनं तु प्रकृतेः अविचल नियमः। पुरा यत्र श्रोतः पुलिनम् अधुना तत्र सरितां विपर्यासं जातः घन विरल भाव खितिरुहा, अयमेव प्रकृतेः नियमः भवति। परन्तु परिवर्तने मध्य परिवर्तने अपि तत्र कश्चन नियमः, तद् नियम विषये अपि पाणिनिना सूचना प्रदत्ता चत एवं प्रकारेण इति एवं नियममाधारीकृत्य कदाचित् आद्यक्षरस्य अक्षरस्य लोपः भविष्यति, कदाचित् अन्त्याक्षरस्य अपि प्रक्षेपः भविष्यति। एवं प्रकारेण तत्र केवलं यत् संघटितं भवति तत् संघटितं जातं पाणिनिना तद्विषये नोक्तं, तद्विषये उक्त्वा अपि भविष्यकाले भाषायाः स्वरूपं शब्दानां पुनर्निर्माणं कथं भविष्यति तद् विषये अपि नेते निर्धारणं कृतम्। अतः इदं भवति विज्ञानम्, इदं भवति पाणिनिः एकः वैयाकरणः न भवति, पाणिनिः एकः जाम्बवतीकारः साहित्यिकः वा काव्यकारः न भवति, सः भवति जे अस्माकं स्वरतन्त्रस्य महान् साधकः अप्रतिद्वन्द्वी वैज्ञानिकः एव भवति, सः भवति भाषा वैज्ञानिकः। अतः आगच्छन्तु सर्वे, अद्य जः विषयः विद्यते अतीव गुरुत्वपूर्णः विषयः, सर्वे जे अनुसन्धातारः अत्र उपस्थिताः सन्ति, अध्यापकाः आचार्याः तथा छात्राः विद्यार्थिनः सर्वेषां कृते अयं विषयः अतीव उपादेयः भवति। प्रोफेसर राधामाधव दास महोदयः, प्रोफेसर किशोरचंद्र पाढ़ी महोदयः सर्वे एतस्मिन् प्रसंगे तेषां अनुसंधानम् अतीव महत्वपूर्णं गुरुत्वपूर्णम् अनुसंधानम् अस्ति। भवन्तः सर्वे तेषां अपि ऑब्जर्वेशन पर्यवेक्षणं श्रोष्यन्ति, अतः वयं सर्वे अद्य उपकृताः लाभान्विताः भविष्यामः। पुनरेकवारं व्यासश्री परिवारस्य ये ये सदस्याः अद्य संयुक्ताः भवन्ति, आउ दिवसांतरेषु अपि संयुक्ताः भवन्ति, मनसा अपि अस्माकं अस्माभिः सह संयुक्ताः सन्ति, वचसा अपि संयुक्ताः सन्ति, अस्माकं ये शुभेच्छवः तेभ्यः सर्वेभ्यः मम शुभकामनाः शुभाकांक्षाः विनिवेद्यन्ते। यथा उक्तं यत् प्रायशः वर्षद्वयं संजातं वा सार्धैकवर्षं जातम् अस्माभिः अयं कार्यक्रमः प्रचाल्यते इति प्रियव्रत महोदयेन उक्तं, नहि अस्माभिः न सञ्चाल्यते,
भवद्भिः एव संचाल्यते सर्वेषां सहयोगेन सर्वेषां प्रोत्साहनेन एव अयम् असाधारणः कार्यक्रमः शतदीप व्याख्यानमालायाः या परियोजना अस्माभिः कृतं तस्याः परियोजनायाः क्रियान्वयनं कार्यान्वयनं न बुद्धेशरेण क्रियते केवलं न प्रियप्रतिन क्रियते न महालामहोदयेन क्रियते नापि हरेकृष्ण सत्पतिना क्रियते भवद्विधानां सर्वेषां सम्मिलित सहयोगेन एव आगच्छन्तु सर्वे मिलित्वा एव कर्म करिष्यामः शास्त्रस्य संरक्षणं शास्त्रस्य संवर्धनं तथा शास्त्रस्य संप्रसारणं करिष्यामः यथा शास्त्रीयं तत्त्वमाधारीकृत्य अस्माकं सर्वे सिद्धान्ताः प्रतिष्ठिताः भवन्तु तेन समग्रं विश्वं आलोकितं भविष्यति दीपावली उत्सवस्य अव्यवहित पूर्वे आलोकस्य उत्सवः अस्माभिः परिपाल्यते सः आलोकः प्रकृतः आलोकः शब्दतः एव आगमिष्यति सः वास्तवः आलोकः भाषायाः एव आगमिष्यति यदि भाषा नास्ति तर्हि अन्धकारः शब्दः नास्ति अन्धकारः तत्रैव दीपावली विद्यते दीपावली वा तत्र विस्फोटक मध्ये दीपावली नास्ति दीपावली तु झर्झरी मध्ये दीपावली नास्ति दीपावली मोमबत्ती मध्ये दीपावली नास्ति दीपावली तु दीपावली मध्ये दीपावली नास्ति यदि शब्द शास्त्रम अस्माकं सुदृढ़म अस्ति यदि भाषा शास्त्रम अस्माकं विज्ञान सम्मतम सुदृढ़म अस्ति तरी समग्रम अस्माकं अंतःकरणम् आलोकितम् अस्माकं बहिर्भागः आलोकितः अस्माकं सर्वं विश्वमेव आलोकितम् दीपावली महोत्सव परिपालन प्रसंगे पुनरेकवारं सर्वेभ्यः मम शुभकामनाः विनिवेद्य पुनरेकवारं सुधाकर मिश्र महोदयेभ्यः जेषां सम्मत्या अद्य एकस्य महत्वपूर्णस्य विषयस्य चर्चा भवति तेभ्यः अपि कृतज्ञतां विनिवेद्य विरमामि विस्तरा धन्यवादाः नमस्कारः नितरां वयम् आचार्याणाम् अनुगृहीतवाचा नूनम् आचार्याणां वाक्वैखरीं शृण्मश्चेत् शृण्मः एव यतोहि पश्यन्तु शब्दे कथं दीपावली वर्तते नूनं स्फोटतत्त्वं व्याकरणे एव अस्ति अतः दीपावली अपि व्याकरणशास्त्रे अस्ति इति आचार्याणां कथं साङ्गत्यं तत्र कथम् इत्युक्ते विषयाणां कथं पारस्परिकसम्बन्धः भवति इति तत्र आचार्याणां वाग्मित्वमेव तत्र निदानं तत्तादृशाः आचार्याः अस्माकं मार्गदर्शकत्वेन प्रतिरविवासरं सत्यपि बाहुल्ये कार्ये अस्माभिः सह उपतिष्ठन्ते इति तत्तादृशाः आचार्याः तेषां चरणनलिनयोः प्रणतिततिः विनिवेद्य सम्प्रति अस्य ये आधारपुरुषाः काशीपरम्परायाम् अधीतविद्याः साक्षात् अपरपाणिनिसदृशाः आचार्याः रामयत्नशुक्लमहोदयानाम् अन्तेवासिनः वादाः अस्मान् उद्दिश्य व्याकरणं भाषाविज्ञानयोः अनयोः अन्तःसम्बन्धः विज्ञाने यद् वाक्यतत्त्वमस्ति यद्वा पदतत्त्वमस्ति यद्वा ध्वनितत्त्वमस्ति यद्वा वर्णतत्त्वमस्ति सेमेंटिक्स इत्यादिकं भाषाविज्ञान आधुनिकभाषाविज्ञाने यादृशं व्याख्यायते तत् पाणिनीयव्याकरणे व्याकरणे कथङ्कारं तत्र व्याख्यायितमस्ति तस्य प्रभावश्च आधुनिकभाषाविज्ञाने लिङ्ग्विस्टिक् इत्यत्र कथङ्कारम् अस्ति इति एतत् सर्वं समाकलय आचार्याः सुधाकरमिश्रपादाः अस्मान् अद्य उद्बोधयन्ति अतः तान् आचार्यान् मिश्रपादान् अनुरुन्धे यद् स्वीय अमूल्यभाषणेन अस्मान् कृतार्थयन्तु इति आचार्याः मिश्रपादाः मधुरं मधुरेभ्योऽपि मङ्गलेभ्यो मङ्गलं पावनं पावनेभ्योऽपि हरेर्नामैव केवलं वार्तिककारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि गुणत्रयं परमादरणीयाः अस्याः सभायाः सभापतित्वं निर्वहन्तः नाम निधिभूताः संस्कृतस्य प्रखर प्रमुख वरिष्ठ नीति रणनीति राजनीति राजतत्त्ववेत्तारः श्री जगन्नाथ संस्कृत विश्वविद्यालयात् आरभ्य राष्ट्रीय संस्कृत विद्यापीठ तः किस विश्वविद्यालय पर्यन्तं नाना पदैः विभागाध्यक्ष संकाय प्रमुख कुलपति इत्यादि पदम अलंकृतवन्तः
पाश्चात्य देशेषु नाना सभा समित्यादिकं विभूषितवन्तः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र द्वारा आयोजितायाः सतज्ञान दीप व्याख्यानमालायाः सभापतयः अस्माकं समेषां पूजा स्थानानि साहित्य शास्त्र धौरेयः स्वनाम धन्याः परमाचार्याः हरे कृष्ण सत्पर कथिवरयाः व्याकरण शास्त्र निष्णात्राः नाना ग्रंथ रचयितारः नियम नीति विशेषज्ञाः पालनकर्तारश्च तरस्परसि पांडित्यं निर्वहन्तः अस्माकं समेषां संरक्षकाः पितृकल्पाः भारतीय संस्कृत समाजस्य गौरवभूताः शिष्यप्रियाः अतीव सरलतया शास्त्र पंक्ति बोधकाः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषण केंद्र द्वारा आयोजितायाः सत ज्ञान दीपमाला याः व्याकरण विभागीय करणधाराः प्रमुखाः प्रोफेसर किशोर चंद्र पाढ़ी महाभागाः ज्ञान विज्ञान पूर्णाः सुहृदाः परंपरागत शास्त्राणां संरक्षणेन सह आधुनिक कोटि विशिष्टाः व्याकरण दीप व्याख्यानमालायाः स्वागत कर्तारः रायगंज विश्वविद्यालय संस्कृत विभागस्य आचार्य प्रवराः प्रोफेसर प्रशांत कुमार महला महोदयः अस्य संपूर्णस्यापि व्याकरण दीप व्याख्यानमालायाः साक्षात संचालकाः अनुजकल्पाः ज्ञान स्वभाव कविता प्रक्रिया परिष्कार दर्शनादि विशिष्टाः नामना अभिप्रियाः डॉक्टर प्रियव्रत मिश्र महाभागाः तथा च अस्य संपूर्णस्यापि कार्य जातस्य भूमिः यत्र वयं क्रीणामः आशुकवयः सकारात्मक चिंतन विशिष्टाः प्राचीन शास्त्राणाम् आधुनिक समाजे नवीन पद्धत्या परिवेषण कर्तारः अस्माकं अग्रजकल्पाः सामाजिक परिस्थिति भावी ज्ञान विशिष्टाः श्री सीताराम वैदिक आदर्श संस्कृत महाविद्यालयस्य साहित्य विभागाध्यक्षाः बादरायण सम्मान भाजाः स्तंभभूताः डॉक्टर बुद्धेश्वर षडंगी महापुरुषाः अन्ये समुपस्थिताः स्वस्व शास्त्र धन्याः नाम धन्याः विद्वांसः छात्राश्च मान्याः डॉक्टर प्रियव्रत मिश्रेण प्रोक्तम् यत् व्याकरण भाषा विज्ञानयोः अन्तः संबंधः इति विषये वक्तव्यमस्ति। यद्यपि मया प्रोक्तम् पारंपरिकम् स्यात् तदा वरम् तत्रस्माकं कारके इत्यस्मिन् सूत्रे अनिभीते इति स्वस्मिन् सूत्रे बहुभ्यः गुणाः पंक्तयः सन्ति तेषां पंक्तीनां व्याख्यानस्य इच्छा आसीत् परन्तु एते उक्तवन्तः नहि तत्र छात्राः अपि भवन्ति तदर्थमपि उपयुक्तः विषयः भवेत् एतदर्थम् उपयुक्तः इति परन्तु स्वीकृत्य महती समस्या यत् अस्माकं संस्कृत जगति प्रसिद्धा ये विषयाः व्याकरण न्याय वेदांत मीमांसा सांख्योग वैशेषिक बौद्ध जैन कुत्रापि भाषा विज्ञानम् इति शब्दः तथा न श्रूयते। भाषा पृथक् अस्ति विज्ञानम् पृथक् अस्ति शास्त्रम् पृथक् अस्ति तर्हि व्याकरण शास्त्रम् न्याय शास्त्रम् श्रूयते परन्तु भाषया सह विज्ञानस्य सम्बन्धः तथा विधा भारतीय परम्परायां न श्रूयते। एषा या परम्परा सा परम्परा पाश्चात्यानां परम्परा इतोपि पुनः यद् अस्ति तैः सह सम्बन्धः एकः तथा परम्परायां नास्ति अपरः अस्ति तर्हि भाषा अस्ति विज्ञानस्य तेन सह कथं सम्बन्धः स्यात् इत्यादिकं तत्र विचारणीयम्। इतोपि किं कथयामः संस्कृतभाषायां व्याकरणं भवतु नाम वयं भाषा आलोचकं शास्त्रं कथयामः परन्तु यथा इदानीं भाषाशास्त्रं भाषाविज्ञानं लिंग्विस्टिक् इत्यादिकं चलति तादृशं किमपि परम्परागतं पुस्तकं तत्र नास्ति ये आधुनिकाः ते लिखितवन्तः। यतो हि अहं तत्र दृष्टवान् भाषाविज्ञानम् इति अधिकृत्य कश्चन श्लोकः तथा संस्कृत समाजे न प्राप्यते आधुनिकाः कपिलदेव द्विवेदी इत्यादयः ये लिखितवन्तः
तत्र भाषा विज्ञानम् इत्यादिकं ते लिखन्ति अस्तु तर्हि तत्र अस्माकं परम्परायां ज्ञान विज्ञान इति शब्दस्य परम्परा अस्ति ज्ञान विज्ञान इति शब्दः उपनिषत्सु गीतासु सर्वत्र प्रायः प्राप्यते इतोपि ऋग्वेदे एकः शब्दः शिक्षा नरः इति शब्दः अस्ति शिक्षा नरः तात्पर्यं श्रेष्ठ प्रेरणा दातारः एवमेव कृते शिक्षा नरः ज्ञान विज्ञान इत्यादीनां शब्दानां तत्र प्रसिद्धे परन्तु भाषा विज्ञानमिति तादृशं प्रसिद्धः शब्दः अस्माकं संस्कृतवाङ्मये नास्ति भवतु नाम परन्तु इदानीं यदि युक्तियुक्तं वचोग्राह्यं बालादपि पाश्चात्याः कृतवन्तः परन्तु तत्रापि सूक्ष्मता अस्ति विशिष्टता अस्ति तर्हि तेषामपि ज्ञानं कर्तव्यम् इत्यादि कृत्वा अस्मिन् विषये वक्तव्यम् अयं भाषा विज्ञान शब्दः व्याकरण शब्दवत योगरूढः तथा भाषा विषयकं विज्ञान विषयकं तद् विशिष्ट विषयकं च किमपि बोधयति महर्षि पाणिनी भाषायां सप्तम व्यवहरति तदर्थं तैः षट् सूत्राणि दत्तानि यथा भाषायां षदवशश्रुवः शक्यश्विशिति भाषायां मयड् बैतयोर् भाषायां अवक्षाच्छादनयोः विभाषा भाषायां स्थेज भाषायां प्रथमायाश्च द्विवचने भाषायां पूर्वं तु भाषायां कात्यायनेनापि प्रत्यये भाषायां नित्यमिति प्रोक्तम् पुनः अत्र प्रश्नः भवति भाषायां किं ते आचार्याः लिखन्ति भाषायां भाषायां तत्र पतञ्जलिना प्रोक्तं लौकिकानां वैदिकानां तर्हि तत्र लौकिकानाम् इत्युक्ते अथवा भाषायाम् इत्युक्ते किं तत्र हिन्दी बङ्ग उड़िया तेलुगु तमिल कन्नड मलयालम असमिया उत्तराखंडी पंजाबी हिंदी अवधि इत्यादीनां बोध तदा उत्तरम् आयाति यत् तत्र आचार्याणां भाषायाम् इत्युक्ते तात्पर्यं लौकिक संस्कृत तत्र वैदिक भाषायां लौकिक संस्कृत भाषायां च संस्कृतात् जाताः सर्वाः अपि शास्त्र संस्कारच्युताः भाषाः अपि संस्कृतत्वेन भाषा विज्ञाने परिगृहीताः भवन्ति तत्र प्रोक्तं च अस्य उत्तरं काव्यादर्शे नाट्यशास्त्रे च काव्यादर्शे आचार्यः लिखते संस्कृतं नाम दैवी वाग् अण्वाख्याता महर्षिभिः तद्भवस्तत्समो देशी इत्यनेकः प्राकृतक्रमः इतोपि सौरी सैनी च गौणी च लाटी चान्या च तादृशे याति प्राकृतमित्येव व्यवहारे सन्निधिम् आभीरादिगिरः काव्येषु अपभ्रंस इति स्मृताः शास्त्रेषु संस्कृतादन्यत् अपभ्रंस तयोदितम् इत्यादि रूपेण तत्र काव्यादर्शे दण्डिना प्रोक्तम् पुनः व्याख्याकारः तत्र लिखते यत् शास्त्रेषु च व्याकरणादिषु च्युत संस्कृतीनां संस्कृताद् अन्यासां सर्वासामेव भाषाणां प्राकृतादीनाम् अपभ्रंस पदबोध्यत्वम् शास्त्रे संस्कृतम् अपभ्रंसश्चेति द्वावेव प्रभेदौ तत्र संस्कृत भिन्नम् अखिलम् अपि अपभ्रंस शब्द प्रतिपाद्यम् इति भावः नाट्यशास्त्रेऽपि भरतमुनिना सप्तदशे अध्याये एतदेव विपर्यस्तं संस्कारगुणवर्जितं विज्ञेयं प्राकृतं पाठ्य नानावस्थान्तरात्मकं तच्च त्रिविधं तच्च विज्ञेयं नाट्ययोगे समासतः समान सप्तैर्विभ्रष्टं देशी मतथापि वा अत्रापि त्रिविधा भाषा संस्कृतं प्राकृतं देशी भेदा भाषाशास्त्रिणः वदन्ति यत् सर्वासु भाषासु मूलं संस्कृतम् एव तच्च द्विविधं ग्राम्यसंस्कृतं वक्तुं शक्नुमः सर्वाः अपि तत्र संस्कृतभाषाः एव सन्ति तत्र नास्ति काश्चित् विप्रतिपत्तयः परन्तु प्रसिद्धाया या भाषा सर्वाः अपि संस्कृतधातुविशिष्टाः एव ते वदन्ति तत्र उड़िया भवतु तेलुगु भवतु तमिल यत्किमपि भवतु सर्वत्र संस्कृतस्य यः धातु विद्यते तत्र अनुस्यूतम् एव विद्यते सौरी सेनी लाटी आभीरी प्राकृत सर्वा अपि भाषा संस्कृत संस्कारच्युताः संस्कृत एव अस्ति यत्
कस्य साधु शब्दस्य कः अपभ्रंशः प्रोक्तं च पतञ्जलिना यत् एकस्यैव गो शब्दस्य बहौ अपभ्रंशाः यथा गावी गोणी गोता गोपा तलिका इत्यादयः इतोपि च भगिनी बहिनी इति शब्दः मुखम् इत्युक्ते मुह तथैव मध्यमम् इत्युक्ते मध्य तर्हि प्राकृतभाषायाम् अपि तथा अन्यासां भाषायामपि ये ये शब्दाः तत्तद् भाषात्वेन प्रगृहीताः सन्ति तत्र अस्माकं समेषां दायित्वं यत् कस्य संस्कृतभाषायाः शब्दः अत्र च्युतः विद्यते एकेन सह तत्र देहल्यां दर्शनं जातम् उत्कलप्रदेशीयः एव आसीत् स सर्वेषां शब्दानां माने आंग्लभाषायाः शब्दः भवतु यस्य यस्याः कस्याः भाषायाः अपि शब्दः भवतु सर्वेषां शब्दानां कृते सः शीघ्रमेव किं करोति धातुनिष्पादनं संस्कृतीकरणं च करोति एवम् अपि जनाः सन्ति हा पाणिनि एवमेव अन्यत्रापि उह्यम् अस्ति हा पाणिनि व्याकरणे या विभाषापदं दत्तम् अस्ति तत्र प्रादेशिकीं भाषां बोधयति भाषा विज्ञानानुसारेण त्रिमुनिपरम्परायाम् एषां शास्त्राणां वयं दार्शनिकरूपेण ग्रहणं कुर्मः तं ग्रन्थम् एव पाश्चात्याः भाषाविज्ञानवादिनः भाषाशास्त्रग्रन्थं भणन्ति यथा वाक्यपदेयमिति अस्माकं परम्परायां वाक्यपदेयम् इति ग्रन्थः दार्शनिकः ग्रन्थः तत्र दार्शनिकाचार्यः भर्तृहरि एवं रूपेण परिगणनं भवति परन्तु तत्र पदस्य चर्चा अस्ति ध्वनेः चर्चा अस्ति वाक्यस्य चर्चा अस्ति इतोपि सर्वेषां विभागानां चर्चा अस्ति तान् सर्वान् अधिकृत्य भाषाविज्ञानवादिनः भाषाशास्त्रिणः तं ग्रन्थं भाषा विज्ञानसम्बन्धी ग्रन्थं स्वीकुर्वन्ति इतोपि तत्र मध्वविरचिते दर्शने अपि तत्र पाणिनिदर्शनं यच्च दत्तमस्ति तस्यापि भाषा विज्ञानत्वेन किं भवति परिगणनं भवति तर्हि संस्कृतभाषा यः एव इदानीं विचार्यते पुनरत्र विचारणा यत् भाषाविज्ञानस्य व्याकरणशास्त्रेण सह अन्तः सम्बन्धः कः आदौ तु अन्तः सम्बन्धः इत्यस्य तात्पर्यं किम् तर्हि अन्तः सम्बन्धः इत्युक्ते परस्परं नैर्भर्यं तर्हि परस्परम् उपकारयोपकारकभावः भाषाविज्ञानस्य पाणिनिव्याकरणेन सह व्याकरणस्य भाषाविज्ञानेन सह कः उपकारयोपकारकभावः इत्यादिकम् अत्र विचार्यते तर्हि व्याकरणं किं तत्र अपभ्रंशेषु अपि प्रवर्तते अयमपि एकः प्रश्नः यतोहि सा भाषा अपि संस्कृतात् संस्कारच्युतिकारणात् प्रवृत्ता अस्ति इतोपि तत्र संस्कृतं तु संस्कृतमेव तर्हि व्याकरणं कुत्र प्रवर्तते तत्र साधुभाषायां प्रवर्तते अथ अपभ्रंशेषु प्रवर्तते किं तर्हि संस्कृतभाषायाः एव विचारः अथवा सर्वासां यः उत्तरयति परनिष्ठितत्वात् पुण्यजनकत्वात् वेदसम्बन्धित्वात् विचारविशिष्टत्वाच्च संस्कृतं तस्य व्याकरणेन सह उपकारयोपकारकभावः विचार्यते यथा वैशिष्ट्यम् अस्याः विद्यते न अन्यस्याः भाषायाः अस्तु तर्हि पाश्चात्यकारणादिभाषाविज्ञानं स्वीक्रियते तदा इत्थं विचारः यथा भाष्यते या भाषा तत्र भाषा अपि पशूनां भाषा पक्षीणां भाषा कीटानां भाषा मौनभाषा प्राकृतभाषा यन्त्राणां भाषा वृक्षाणां भाषा नदीनां भाषा सङ्गीतभाषा इतोपि लोके यावन्ति कर्माणि तावत्यः भाषाः यथा कार्यालयीया भाषा न्यायालयीया भाषा ग्रामीणा भाषा शास्त्रीया भाषा प्रादेशीया सर्वे अपि स्वस्व भाषाभिः भासन्ते पार्थक्य कारणं किम् भाषायां यच्च पार्थक्यं जातं तत्र कारणं किं तर्हि तत्र योनिभेदात् कारणं कुत्रचित् पारिभाषिकशब्दभेदात् तासु विभागेषु केचन व्यक्तं वदन्ति केचन अव्यक्तं वदन्ति तत्र व्यक्तोनां
कंठ ताल जिह्वा मूर्धा नासिका हरस्व दीर्घ प्लुत अल्प प्राण महाप्राण उदात्तानुदात स्वर धर्म विशिष्टत्वे सति प्रत्यक्षा प्रत्यक्ष धर्मा धर्म नीति अनीति विषय अर्थबोधकत्वं व्यक्तत्वं ऐसा याम भाषाम केवलम मनुष्याः वदन्ति अन्यच्च कंठ ताल जिह्वा मूर्धा नासिका हरस्व दीर्घ प्लुत अल्प प्राण महाप्राण उदात्तानुदात स्वरितादि धर्म विशिष्टत्वे सति ध्वनि मात्र बोधकत्वे सति मनुष्य पशु पक्षी प्रकृति तात्पर्य वशाद अर्थ बोधकत्वं अव्यक्तत्वं तत्र मनुष्याणां भाषा या कृते शिक्षा शास्त्रे प्रोक्तमस्ति कथं तत्र आयामः भवति प्रयासः भवति तर्हि लिखितं पाणिनिना आत्मा बुद्ध्या समेत्यर्थान् मनोयुङ्क्ते विवक्षया मनः कायाग्निमाहन्ति स प्रेरयति मारुतम् मारुतस्तूरश्चरणी मन्द्रं जनयति स्वरम् प्रातः सवनयोगन्तं छन्दो गायत्रमाश्रितम् इतोपि अष्टौ स्थानानि वर्णानां पुरः कण्ठः शिरस्तथा जिह्वा मूलं च दन्ताश्च नाष्टिकोष्ठौ च तालु च पशुपक्षी यन्त्र सङ्गीतादिष्वपि शिक्षा प्रमाणम् चासस्तु वदते मात्रां द्विमात्रां त्वेव वायशः सिखी रौति त्रिमात्रं तु नकुलस्वरधमात्रकम् अबालु अलाबु वीणा निर्घोषो दन्तमूल्यः स्वराननु अनुस्वारस्तु कर्तव्यो नित्य रोषश्रेषु च इत्यादि विचारणीयोऽयं विषयः यत् सर्वे स्वस्वरीत्या वदन्ति बालकः इव वृद्धः आदिवासी वनवासी ग्रामवासी इत्यादयः तत्र कथनोपकथने यस्य प्रयोगो भवति तस्य कृते भेदत्रयं भाषा भाषा च बोली इत्युक्ते गृहे परिवारे ए वदन्ति तस्य कृते बोली इति प्रयोगः भवति विभाषाणां प्रदेशं यावत् यत् चलति सा विभाषा भवति भाषा परिष्कारपूर्णं परिवारगृहप्रदेशदेशदेशान्तरं यावत् यच्च व्यवहारात् व्यवहारतां निर्वहति सा भाषा भवति तत्र एतावत् संभ्रांत परिक्षेत्रे निवसन्ति तेषां वचनानां कृते उन्नता भाषा इति व्यवहारो भवति अन्यत्र ये सामान्यरीत्या स्वदेश मात्रम अधिकृत्य व्यवहरन्ति तेषां कृते सामान्य विभाषा इति व्यवहारो भवति भाषा कथम स्पष्टा जाता साधुभूता भाषा एवं विकृता भाषा बोली भाषा अत्र कारणं किं तर्हि आचार्यः लिखते तत्र अस्माकं भाषा कथम स्पष्टा जाता साधुवा जाता तत्र कारणं किं तासु भाषासु उच्चता प्रदायकाः के सन्ति अस्माकं ऋषयः महर्षयः ज्ञानिनः भाषाशास्त्रिणः बुद्धिमन्तः पाणिनि शिक्षायां येन धौतागिरः पुंसां विमलैः शब्दवारभिः तमश्च ज्ञानजं भिन्नं तस्मै पाणिनये नमः येन पाणिनिना विमलैः क्लिष्ट अपशब्द रूप पंक संसर्ग रहितैः शब्दैः शब्दाः एव वारिणि तैः शब्दवारभिः अनपभ्रंश संस्कृत अनपभ्रष्ट संस्कृत शब्द रूप सलिलाधाराभिः पुंसां गिरो धौताः प्रक्षाल्य विशदी कृताः अज्ञानचञ्च तमः कलुषं भिन्नं सूर्येत सूर्योदयेन रजनि जन्यतां मिश्रमिव विदारितम् तस्मै शिक्षा व्याकरण वेदांग प्रकाशस्य संप्रदायस्य च प्रवर्तयित्रिणे पाणिने नमः द्वितीयं च उदाहरणं तत्रैव अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरोन्मीलितं मेन तस्मै पाणिने नमः तर्हि एते आचार्याः ऋषयः सर्वे किं कृतवन्तः भाषायाः साधुतां प्रतिपादितवन्तः बंग विषय बंग भाषा विषय अपि एषा प्रसिद्धि अस्ति यत् आचार्य ईश्वरचंद विद्यासागर महोदय बंग भाषायाः परिष्कारं कृत्वा नवीनं उचितं च रूपं ददौ तथैव प्रायः सर्वेष्वपि क्षेत्रेषु केचन योग्याः भाषायाः ब्रजभाषायाः तुलसीदासः रहीमः कबीरः सूरदासः यत् किमपि वैशिष्ट्यं प्रदाय भाषायाश्च स्थिरीकरणं कृतवन्तः ईश्वरः एव प्रोक्तं च गीतायां भगवता श्रीकृष्णेन निमित्तमात्रं भव सभ्यसाच तथैव पाणिनि शिक्षायामपि आचार्य पाणिनिः लिखते येन अक्षरसमाम्नाय मधिगम्य महेश्वरात् शिक्षणं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः तात्पर्यम् आचार्य पाणिनिरपि भगवतः महेश्वरात् चतुर्दशं पर्णजालं प्राप्य चतुःसहस्राणि
सूत्राणि निरमाय रचनांचकार भारतीय वैदिक परंपरानुसारेण सर्वप्राचीनम् अस्माकं वेदाः तत्र नीतम् यच्च ज्ञानं तदधिकृत्यैव सर्वे विचाराः प्रचाराः प्रसाराश्च अभवन् प्रोक्तं च मनुस्मृतौ वेदोऽखिलो धर्ममूलम् वाक्यपदीयकारोऽपि एकस्य सर्वबीजस्य यस्य चेयम् अनेकधा भोक्तृभोक्तव्यरूपेण भोगरूपेण चैस्थिति प्राप्त्युपायोऽनुकारश्च तस्य वेदो महर्षिभिः एकोऽप्यनेक वर्तमेव समाम्नातः पृथक् पृथक् तत्र तस्य साधुशब्दस्य यदा उच्चारण कर्तारः अंगवैकल्यकारणात् अशुद्धम् उच्चारणम् कृतवन्तः तदारभ्य असाधुत्वसृष्टि परिकल्पना ततः एव भाषा भाषान्तरम् इत्यादि विषयाः समागताः इतोऽपि ते असाधोऽपि साधुत्वेन तेषाम् परम्परायाम् स्वीकृताः भवन्ति एषाम् परम्परायाम् साधुशब्दानाम् ज्ञातारः न सन्ति तेषाम् परम्परायाम् असाधवः शब्दा एव साधुत्वेन परिगणिताः भवन्ति लिखति भर्तृहरिः वाक्यपदीये पारम्परयात् अपभ्रंसापि गुणेश विधातृषु प्रसिद्धिमागतात् एषु तेषाम् साधुरवाचकाः दैवीवागभ्यकीर्णेयम् असक्तैरभिधातृभिः अनित्यदर्शिनाम् तस्मिन् वादे बुद्धिविपर्ययः आदौ यास्माकं वैदिकभाषा आसीत् तस्याः ज्ञानार्थं सृणङ्ग परिकल्पना कृता आसीत् प्रोक्तं च छन्दः पादौ तु वेदस्य हस्तौ कल्पोत्पठ्यते ज्योतिषामयनं चक्षुर्निरुक्तं श्रोत्रमुच्यते शिक्षाघ्राणं तु वेदस्य मुखं व्याकरणं स्मृतं तस्मात् साङ्गमधीत्यैव ब्रह्मलोके महीयते भारतीया शिक्षा प्रणाली तस्यां भाषा विज्ञान विषयक अध्ययनार्थं भाषा विज्ञानमिति शब्दो आदौ नासीत् परन्तु तस्य स्थाने व्याकरणं शब्दानुशासनं शब्दशास्त्रं निर्वचनशास्त्रम् एते शब्दाः आसन् तेनैव भाषागतानां शब्दानां विश्लेषणं भवति स्म इदानीं भवत्यपि तत्र प्रतिविषयं शास्त्राणि कार्यं कुर्वन्ति स्म यथा उच्चारणार्थं शिक्षाशास्त्रं प्रकृतिप्रत्यय आगमादिदेश विषये व्याकरणशास्त्रं निर्वचनार्थं निरुक्तशास्त्रं छन्दः ज्ञानार्थं छन्दः शास्त्रं परन्तु 1786 मध्ये विलियम जोन्स महोदयानां संस्कृत लैटिन ग्रीकादीनां तुलनात्मक अध्ययनेन एषः प्रकल्पः प्रारब्धः पाश्चात्यदेशेषु अस्य भाषा विज्ञानस्य बहूनि नामानि सन्ति यथा कंपरेटिव ग्रामर कंपरेटिव फिलोलॉजी ग्लासोलॉजी ग्लॉटोलॉजी इत्यादि यतो ही भाषा विज्ञानम सर्वदैव तुलनात्मकम् एव भवति आधुनिकाः वदन्ति यत् अस्माकं यानि षडङ्गानि तेषु चत्वारि व्याकरणं निरुक्तं शिक्षा छन्दः इत्यादीनि भाषा विज्ञानेन सह सम्बन्धम् स्थापयन्ति ज्योतिषं कल्पं च गणित विज्ञानेन सह सम्बन्धम् स्थापयन्ति वाङ्मय विशिष्टं सर्वम् अपि वर्धनं भाषा विज्ञानम् अधिकृत्य तथा च यंत्र संवर्धनम सर्वमपि गणित विज्ञानम अधिकृत्य प्रवर्तते तेषां मते भाषा विज्ञानम गणित विज्ञानं च सर्व प्राचीनं विज्ञानम इदमेव अधिकृत्य सर्वम एधते परन्तु वयं पारंपरिकाः मूल रूपेण परमं विज्ञानत्वेन वेद ज्ञानम आत्म ज्ञानम एव स्वीकुर्मः इति अनयोर् मध्ये पार्थक्यम् भाषा विज्ञानम अस्मिन् विषये किञ्चित् तत्र शब्दार्थ विश्लेषणम् अस्माभिः क्रियते भाषायाः विशिष्टं ज्ञानं भाषा विज्ञानं तत्र वैशिष्ट्यं च केन धर्मेण सर्वाङ्ग व्याकृतत्वेन सर्वाङ्गत्वं च ध्वनि पद वाक्य अर्थादि भेदेन यतो हि या कापि भाषा भवेत् यदि तस्य ध्वनि ज्ञानं तात्पर्यं उच्चारण ज्ञानं नास्ति तदा समक्षं सत्वेपि अर्थावगतिर्न भवति यदि पदज्ञानं नास्ति तर्हि तत्र कुत्र पर्यन्तं कस्यांशस्य कोऽर्थः कुत्र पर्यन्तं सहयोच्चारणं कुत्र विरामादिकं ज्ञानं न भवति पुनः तत्र वाक्यस्य स्वरूपं किमिति तदपि स्पष्टं न भवति सर्वं सत्त्वे अपि यदि अर्थज्ञानं नास्ति तदा तस्य समक्षं कथने अपि प्रवृत्तिर्न भवति अस्य भाषाविज्ञानस्य नाना विदुषां मते नाना लक्षणानि सन्ति यथा भाषा विज्ञानं तस्य नाम भवति यत्र सामान्य रूपेण मानवीय भाषायाः
कस्यापि विशिष्टायाः भाषायाः रचना ऐतिह्यस्य सहैव प्रादेशिकानां भाषाणां बोलीनां च पारं साम्यवैषम्ययोः तुलनात्मकम् अध्ययनं यत्र कृतं भवति तस्य कृते भाषा विज्ञानमिति व्यवहारः भवति। आंग्ल भाषायाम् अपि एषा परिभाषा उपलभ्यते। हाँ, विज्ञान पदम अत्र विचारणीय यतो हि अत्र लिखति अत्र विज्ञान पदम भौतिक विज्ञान सदृशम गणित विज्ञान सदृशम तत्त्वनिष्ठं नास्ति। यत् द्वयोः तत्त्वयोः संयोगेन परिमाणो अयम् उत्पद्यते यथा भौतिकं विज्ञानं रासायन विज्ञानं गणित विज्ञानं पुष्टयति यथा 2+2 तथा 4 भवति अत्र त्रीणि पञ्च न भवति परंतु भाषा विज्ञाने कथम यत्ता तथा यत्ता न संभवति अपितु द्वयोः ध्वन्योः मेलनेन एकस्यां भाषायां एकप्रकारकं परिवर्तनं लक्षितं भवति अन्यासु भाषासु अन्य प्रकारस्य। अतः वयं वक्तुं शक्नुमः यत् भाषा विज्ञाने शब्दस्य तात्त्विकी आलोचना तात्विकं दर्शनं तात्विकं विश्लेषणं विवेचनीयं भवति। यथा विज्ञानं प्रत्येकं वस्तुनः अंगं प्रत्यंगं सूक्ष्मतमं अवयवम् अधिकृत्य विवेचनं विश्लेषणं करोति तथैव भाषा विज्ञानमपि वर्णपदवाक्यानां सूक्ष्मतमानां अवयवानां विश्लेषणं करोति। विज्ञानस्य उद्देश्यम् एव यत् कार्यकारणभावयोः नित्यता विश्लेषणस्य स्थापना। विज्ञानं वदति यत् अमुक कारणात् अमुक कार्यम् उत्पद्यते तथैव भाषा विज्ञानमपि इमं कार्यकारणभावपक्षम् एव उपस्थापयति। इदम् अपि वदति यत् विभिन्नासु परिस्थितिसु इदं विचित्रं परिवर्तनं भवति। अन्यस्मिन् विज्ञाने अपवादो नास्ति परन्तु भाषा विज्ञाने अपवादस्य संख्या पर्याप्ता अस्ति। अस्मिन् नियमानुभूत्योः समन्वयो अस्ति अतः भाषा विज्ञानं शुद्धं न भूत्वा अत्र मिश्रितं विज्ञानम् अस्ति। इदं विज्ञानं विज्ञानम् अस्ति अथवा कला अस्ति इति द्वितीयः प्रश्नः। विज्ञाने विकल्प विप्रतिपत्त्योः स्थानं न भवति तस्य निर्णयः शाश्वतम् अस्थायी च भवति परन्तु कलायां विकल्पात्मिका प्रतीतिर्भवति। कला देशकालादि भेदात् भिन्ना भवति अतः ज्ञानस्य शाखाद्वयं कला विज्ञानं च शाश्वत मूल्य विशिष्टं रसबोधरहितं विज्ञान कोटिम आटीकते परिवर्तनशील मूल्य विशिष्टं रसबोधयुक्तं अटीकते। उभाभ्यां दृष्टिभ्यां यदि विचारः क्रियते तदा भाषा विज्ञानं कलायां न्यूनम् अपितु विज्ञाने अधिकं गच्छति। वैज्ञानिकी दृष्टिः सर्वांगपूर्णं विवेचनं सामंजस्यं लाघवादि गुण कारणात् इदं विज्ञानम् एव। तर्हि कस्यापि वस्तुनः साधयितुं ज्ञातुं वा यंत्राणि अपेक्षन्ते तथैव अस्याः भाषायाः विश्लेषयितुमपि यंत्रवत् व्याकरणशास्त्रं कार्यं करोति। तस्य व्याकरणस्यापि बहूनि लक्षणानि सन्ति शास्त्रेषु प्रोक्तानि सन्ति तत्र लक्षलक्षणे व्याकरणं व्याक्रियन्ते वितुपाद्यन्ते असाधु शब्देभ्यः साधु शब्दाः पृथक्क्रियन्ते अनेनिति व्याकरणम् एवमेव बहूनि लक्षणानि सन्ति। व्याकरण अध्ययनस्य बहूनि प्रयोजनानि अपि तत्र निगदितानि सन्ति। तत्र मनुष्यस्य अग्रे सरामः यतोहि कालः शनैः शनैः गच्छति। मनुष्यस्य नैसर्गिको गुणः जिज्ञासा। जिज्ञासा एव मानवस्य बौद्धिक विकासस्य कारणमिति। जिज्ञासा कारणादेव प्राचीनैः ऋषिभिः स्थूलतत्त्वैः सह गंभीर सूक्ष्मतत्त्वानाम् उपरि अपि चिन्तनं कृतम्। सूक्ष्मतत्त्वानि इत्थं सन्ति वाक्तत्त्वं मनस्तत्त्वं प्राणतत्त्वमिति। एषु वाक्तत्त्वस्य मनस्तत्त्वस्य च भाषाशास्त्रेण सह साक्षात् सम्बन्धो विद्यते। तत्त्वस्य विश्लेषणस्य नाम ऋक्, मनस्तत्त्वस्य विश्लेषणस्य नाम यजुः, प्राणतत्त्वस्य विश्लेषणस्य नाम सामिदत्तम्। प्रोक्तं च ऋचं वाचं प्रपद्ये मनो यजुः प्रपद्ये साम प्राणं प्रपद्ये इति। महर्षि पतंजलि महाभाष्यस्य आरंभे पस्पसान्निके भाषाशास्त्र संबंधितान् नैकान् मन्त्रान् उद्धृतवान्। तेषां मन्त्राणां भाषाशास्त्रीयं व्याकरण दृष्टि विषयकं व्याख्यानम् अपि अकरोत्। प्राचीनैः ऋषिभिः
सर्वेषां शास्त्रीय चिंतनानां वेद एव स्वीकृतः एतदर्थमेव वेद षडंग परिकल्पना कृता विद्यते। तत्र प्रसिद्धेषु व्याकरणेषु इदानीं पाणिनीय व्याकरणम् एव अन्यतमं भवति। तर्हि आचार्य पाणिनेः भाषा विज्ञानं प्रति कीदृशं योगदानम् अस्माभिः विचार्यते। चतुर्दश सूत्रेषु संस्कृतस्य संपूर्ण वर्णमाला कल्पिता, तत्र क्रमः स्वरः अन्तस्थः पंचम चतुर्थ तृतीयादि प्रथमानां अस्पर सुवर्ण परिकल्पना ऊष्मध्वनि ध्वनि विज्ञान दृष्ट्या क्रमो अयम् वैज्ञानिकः। द्वितीय क्रमे प्रत्याहार परिकल्पना संक्षेपण विधि आद्यन्ताभ्याम् अवयवाभ्याम् अवयवी समुदायः आक्षिप्यते। तृतीय संधि नियमः ध्वनि विज्ञाने वर्ण परिवर्तन संबंधी सिद्धांतं विशदेति। पद विज्ञानं सुप्तिगन्तं पदम् इत्यादि रूपेण। पंचम क्रमे ध्वनिनां अस्थान प्रयत्नानुसारेण वैज्ञानिकं वर्गीकरणं ध्वनि विज्ञान दृष्ट्याति उपयोगी विद्यते। षष्ठ क्रमे सर्वं नाम धातुजमाः उपसर्ग प्रत्याभ्याम योगेन सप्त निर्माणम्। सप्तम क्रमे कृत्तद्धित प्रकरणे प्रक्रियासु प्रत्येकं प्रत्ययस्यार्थं ज्ञाप्य अर्थ विज्ञानस्य आधार प्रतिपादन। तुलनात्मकं भाषाशास्त्रं पाणिनिः लौकिकानां वैदिकानां च तुलनात्मकं अध्ययनं कृत्वा तुलनात्मक भाषाशास्त्रस्य जन्म दत्तवान्। आचार्य पाणिनिः षट्सु सूत्रेषु भाषायामिति उक्तवान्। पारिभाषिक पदानां निर्माणं पाणिनिः टी घू घी इत् घा इत्यादि पारिभाषिकान् लघु लघु शब्दान् योजयित्वा शब्द निर्माणस्य आधारशिलाम् अयच्छत्। इतोपि द्वितीयः हरिषेः कात्यायनः सब कात्यायनः वार्तिकं विधाय भाषा संबंधे विकासस्य उल्लेखं कृतवान्। वार्तिक लक्षणं यथा प्रसिद्धं उक्तानुक्त दुरुक्तानां चिंता यत्र प्रवर्तते तं ग्रंथं वार्तिकं पराहो वार्तिक ज्ञामनेषणः। भाषा विकासः लोकव्यवहारस्य महत्त्वं विभाषाणां सत्ता शब्दार्थयोः नित्य संबंधत्व प्रतिपादनं तृतीय क्रमे तत्र महर्षि पतंजलिः तेषां भाषाशास्त्र निमित्तं योगदानं व्याकरणे दार्शनिक पक्षस्य स्थापना ध्वनि स्फोट सिद्धांतानां स्थापना शब्दार्थ स्वरूप निर्धारणं शब्द नित्यत्व अनित्यत्व विमर्शः। अत्र अंतःसंबंधः तत्र सामान्य दृष्ट्या अस्माभिः विचार्यते, ते ऋषयः उक्तवन्तः। परन्तु अत्र एका उक्ति प्रसिद्धा अस्ति यत् प्रथमं भाषा ततः व्याकरणम् इति पद्धत्या भाषा प्रतिक्षणं विकृतिं याति। तत्र कारणं मुख अस्थान विकृति कारणात् बालानाम् उच्चारणात् वृद्धानाम् उच्चारणात् प्रेमणा विकृत परंपरावशात् उतीर्थ गुरु कारणात् तत्र व्याकरणं भाषा प्रतिक्षणं तत्र व्याकरणं भाषां प्रतिक्षणं धृत्वा विकृतितः दूरं योजयति। द्वितीय क्रमे भाषा प्रयोगः संहितावत भवति, परन्तु तत्र व्याकरणं पद विभागं उच्चारणं यति विभागं दर्शयति। तत्र पदे प्रकृति प्रत्यय विभागः सुबन्त तिगन्त कृदन्त तद्धितान्त समास संधि हलन्त अदन्तादीनां विभागं व्याकरणशास्त्रं निरूपयति। साधुत्वं च अनिरूप्य पुण्यं पापं विशिष्टत्वं अशिष्टत्वं च व्याकरणं स्पष्टयति। एकश्चैव शब्दश्च शास्त्रभेदात् देशभेदात् प्रक्रियाभेदात् विग्रहभेदात् समासभेदात् बहवः अर्थाः भवन्ति, तदपि व्याकरणं विवेचयति। भाषायाः शास्त्रीयत्वसंपादने व्याकरणशास्त्रस्य महती भूमिका। कर्तृवाच्य कर्मवाच्य भाववाच्य कर्म कर्तृवाच्यादि बोधने व्याकरणम् अहं तत्त्वं निर्वहति। भवतु वा ज्ञाने सत्त्वेपि रहस्योद्घाटनं व्याकरणम् एव करोति। भाषायां विद्यमानं यच्च वैचित्र्यं तत्र ऐक्यम् आपादयति व्याकरणशास्त्रम्। यथा च प्रोक्तं सर्वं नाम धातुजमाः वैचित्र्यं स्वप्रक्रिया माध्यमेन मूलं प्रतिनयति। भाषायाः ये अवयवाः ध्वनितत्त्वं वर्णतत्त्वं स्वरव्यञ्जनतत्त्वं उच्चारणस्थानम् आभ्यन्तरबाह्यभेदाः
उदात्त अनुदात्त स्वरित व्यवस्था सर्वा अपि परिकल्पनाः लौकिकार्थ बोधन पूर्वकम् स्फोटादि परमार्थ साधनार्थमिति बोधयति व्याकरणम् प्रोक्तं च वाक्यपदीये इदमाद्यं पदस्थानं सिद्धि सोपान परमणाम् इयम् हि मोक्षमाणानाम् अधिः महाराज पद्धति व्याकरणं परिमार्जकं शास्त्रं भाषा परिमार्जा अस्ति भर्तृहरि अनुसारेण ज्ञानं निरवयवं सा निरवयवं अर्थश्च सावयवः परंतु कस्य शब्दस्य कोऽर्थः इति निश्चेतुं व्याकरणं परमं प्रयोजनं भक्ति प्रोक्तं च अर्थ प्रवृत्ति तत्त्वानां शब्दा एव निबंधनं तत्त्वावबोधः शब्दानां नास्ति व्याकरणादृते सर्वेषां ज्ञानार्थ योजनायां व्याकरणमेव भूमिकां निर्वहति एतेषु सर्वेषु सत्सु अपि यदि योग्यस्य गुरोः सान्निध्यं न स्यात् तदा किमपि न भवितुम् अर्हति यतो हि योग्यः गुरुः एव हारकः तारकः भवति इत्युक्त्वा अत्रैव अवसरं कल्पितवद्भ्यः सर्वेभ्यः विद्वत् तल्लजेभ्यः धन्यवादं विकीर्य अत्रैव विरमामि नमामि प्रियप्रति नितान्तं कृतकृत्याः वयम् आचार्याणां सूक्ष्मक्रिया यद् भाषाविज्ञानं पाणिनीयव्याकरणेन कथङ्कारं तत्र प्रभावितं दृश्यते किञ्च आधुनिकभाषाविज्ञाने वर्णपदवाक्यर्थविज्ञानानि यानि परिकल्पितानि पाणिनीयव्याकरणे कथङ्कारं पाणिनीयशिक्षायां वा महाभाष्यकृता वा कथङ्कारं पारम्परिकदृष्ट्या विवेचितानि इति समग्रमपि तत्त्वं समाकलय्य अत्र अनयोः कथङ्कारं सम्बन्धः भवति तेन कथम् आधुनिकभाषाविज्ञानेन सह पाणिनीयव्याकरणस्य कथङ्कारं सम्बन्धः भवति इति सुष्ठु प्रतिपादितवद्भ्यः अस्मदग्रजतुल्येभ्यः आचार्येभ्यः सुधाकरमिश्रपादेभ्यः वयम् अत्र कार्तज्ञवचांसि वितनुमः सम्प्रति आचार्याः षडङ्गिवर्याः आचार्याः न सन्ति पाडि महोदय न सन्ति अच्छा न सन्ति तर्हि हा अस्तु इदानीं सत्पति महोदयाः सन्ति अन्यथा आचार्याः सन्ति हा आचार्याः सन्ति न सत्पति महोदयाः तु सन्ति अन्ये के सन्ति वरिष्ठाः वैद्यकगृहे सन्ति अस्तु सन्ति वा न सन्ति तेपि न सन्ति तर्हि अस्तु समयोपि सञ्जातः अयं तावत् प्रशान्तमहलामहोदय एव वाक्यद्वयेन समन्वयं करोतु हा हा करि दे तमेव करोतु अस्तु अग्रे अस्य कार्यक्रमस्य समन्वयकाः आचार्याः बुद्धेश्वर षडङ्गी महाभागाः प्रार्थ्यन्ते यत् समन्वयनं कृत्वा ततः अग्रिमे रविवासरे कः खलु विषयः कश्च वर्ता इति एतत् सर्वम् उक्त्वा अस्मान् सर्वान् अनुगृह्णन्ति इति आचार्याः षडङ्गीवर्याः धन्यवादाः प्रियव्रत महोदयाः वस्तुतः सुधाकर मिश्र महोदयः अस्माकं युवानः विद्वांसः शास्त्रेषु कृतभरि परिश्रमः समासम् आधारीकृत्य एतेषां बहु मूल्यवत् पुस्तकं विद्यते मयापि अधीतं दृष्टं पुनश्च अपरूपी ग्रन्थः समागतः सुधाकर जी अभिलेखलिपिशास्त्रम् लिपिशास्त्रं नाम भाषाविज्ञानं कृते एव तत्र तैः लिखितं सौभाग्यात् अस्माभिः काशीपरम्परानुसारेण व्याख्यानमध्ये श्रुतं व्याख्याने यत् शास्त्रीयगहनतत्त्वं वर्तते तत्तत्त्वम् आचार्यैः आविष्कृतं व्याकरणाः सन्ति ते तु सम्यक्तया एव जानन्ति
कथम भाषायाः उत्पत्ति भाषायाः विकास विशेषतया आचार्य ही उक्तम प्रायश ग्रंथे अस्ति न वा यानी यत् अंग वैक्लव्यात् आदौ अपभ्रष्ट भाषायाः वा भाषायाः विकृति ही समागता सविषय ध्येय भवति कथम व्याकरणानां मनसि समागता यत् भाषायाः परिवर्तनं भाषायाः विकृति भवति तत्र तु सुधाकर मिश्र महोदय सम्यक् उक्तम् आदौ व्याकरणानां मनसि प्रश्नः समागतः केन उपायेन किमर्थं विकृति यथा वयं सर्वे पश्चिमबङ्गवासिनः पश्चिमबङ्गवासिनः शृण्वन्तु तत्र अङ्गविकारः नास्ति किन्तु भौगोलिकप्रवाहः तथैव अस्ति यत् प्रायशः अकारस्य उच्चारणं न भवति बस इति वयं वदामः ते बास वदन्ति तथैव तत्रापि दक्षिणभारते भवन्तः पश्यन्तु प्रायशः तकारस्य प्रयोगः न भवति तत्स्थाने ते थ वदन्ति कदाचित् दकारस्य प्रयोगोऽपि सम्यक्तया ते न कुर्वन्ति तत्रापि अकारस्य बाहुल्यं दृश्यते राम इति यदा वयं वदामः राम ते तु राम इति वदन्ति आचार्यैः यथा अभिनं तत्त्वं यत् आदौ तेनैव प्रकारेण भाषायाः विकृतिः जाता तदनन्तरं पुनश्च बहूनि कारणानि आचार्य आविष्कृतानि व्याकरणस्य यत् महत्त्वं वर्तते भाषाशास्त्रदृष्ट्या तदपि सम्यक्तया एव अस्माकं पुरस्तात् तैः उपस्थापितम् अस्मिन् विषये यदि परवर्तिनी पर्याये कदाचित् चर्चा भविष्यति तर्हि किशोरपाडिमहोदयानां मुखारविन्दात् वयं श्रोष्यामः अन्येपि भाषाविज्ञानिनः ये सन्ति तेषां मुखात् अपि वयं श्रोष्यामः अद्य अस्माकं सौभाग्यं व्यासश्रीपरिवारस्यापि सौभाग्यं यत् सुधाकर्मिश्रमहोदयानां मुखारविन्दात् वैखरी निर्गता या वैखरी तु भाषाविज्ञानं सम्पूर्णतया परिष्कृतवती तेन वयं धन्यधन्याः मधुमयी वैखरी निःसृता भवतां वैखरी अतः वयं कृतकृत्याः गुरुणां साक्षात् आशीर्वादः इदानीं भवताम् उपरि एव पतितः अत एव भविष्यत् उज्ज्वलमयं नास्ति अत्र सन्देहस्य अवसरः अद्य महता श्रमेण ये अत्र समागताः समुपस्थिताः सन्ति आदौ अहम् अस्माकं महाविद्यालयस्य बहुवारं तेषां प्रसङ्गे मुखर्जी महोदयैः मम कृते उक्तं यत् सुधाकरः अतीव शोभनीयः छात्रः समीचीनः समीचीनः शास्त्रे तस्य महती गतिः प्रवेशः अस्ति महान् प्रवेशः अस्ति अस्माकं तत्र व्याकरणम् अप्सुनाल् रूपेण अनर्स् रूपेण पाठ्यते पुनः कम्पल्सरि सब्जेक्ट् रूपेण आचार्यकक्षायां इति सुधाकरः पुनः शशि अपि अस्ति शशिभूषणः अन्ये विद्यन्ते न न न अच्छा द्वौ एव साधु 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 साहित्ये तु भवान् महान् अच्छा भवतु भवतु अग्रे सरत् तर्हि आचार्याणां चरणकमले धन्यवाद पुष्पाञ्जलिं व्याहरामि ते तु सदा सर्वदा अस्माकं प्रोत्साहनकल्पवटवृक्षाः तेषाम् आशीर्वाद सदा सर्वदा अस्माकं पाथेयः भवति यत्र कुत्रापि सन्तु ते झटित्येव वदन्ति व्यासश्री ज्ञानदीपव्याख्यानमालायाः एवं न स्यात् कदापि प्रतिबन्धः न स्यात् कुत्रचित् विरामः न स्यात् तदा तु अन्तिमः स्यात् शतव्याख्यानानन्तरम् एव वयं विरामं स्वीकुर्मः विरामस्तु नास्ति तेषां
आशीर्वादेन वयं सदा सर्वदा प्रोत्साहिताः व्यासश्री परिवारोऽपि प्रोत्साहितः भवति अतः पुनः तेषां चरणकमले नमस्कार वाक्यं नमस्कार पुष्पाञ्जलिं समर्पयामि। अद्य जी आधारपुरुषः सुधाकर मिश्र महोदयः वस्तुतः ते तु शास्त्रीय विद्वांसः सन्ति तेषामपि अद्य उपस्थिति अस्माकं कृते गौरवभूता अतः तेभ्यः धन्यवाद पुष्पाञ्जलिं व्याहरामि। प्रशांत कुमार महला महोदयाः अस्माकं कनिष्ठ भ्रातृकल्पः मित्रकल्पः सुहृद्वर्याः शास्त्रैकदक्षाः सदा सर्वदा छात्रान् प्रोत्साहयन्ति अस्मानपि प्रोत्साहयन्ति तेषाम् उपस्थिति अस्माकं कृते गौरवान्विता भवति अतः तेभ्यः अपि धन्यवाद पुष्पाञ्जलिं व्याहरामि। प्रियव्रत मिश्र महोदयाः कथनेन अलम् यथा सुधाकर मिश्र महोदयैः विशेषणत्वेन सर्वेषां प्रियाः प्रियव्रतपादाः उक्तं वस्तुतः अस्माकं सर्वेषां ते प्रियभूताः सन्ति इदानीम् एनसीईआरटीं प्रति गमिष्यन्ति तत्र भारतवर्षे ये छात्राः पठन्ति माध्यमिकस्तरे तेषां पाठ्यक्रमः कः स्यात् केन उपायेन पाठ्यक्रमस्य संयोजनं स्यात् तदर्थं ते कार्यं करिष्यन्ति एतत्तु अस्माकं गौरवं भवति अस्माकं परिवारस्य जनः तत्रैव गत्वा कार्यं करिष्यति अस्माभिः एव सदा सर्वदा आशीर्वादः। प्रियव्रतर कोण एनसीईआरटी रे भई जाय छी नियुक्ति ना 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 सारे गोटे वर्कशॉप अछि सेट जेबे से ओ वर्कशॉप रे जेबे कोर्स करिया पई हां कोर्स करिया पई हां हो हो सेट मासे खंडे रहइबो मासे खंडे सात आठ हां सात आठ दिन बड़ा बढ़िया बढ़िया सर सही काम है तो फिर मन इच्छा से न्यू एजुकेशन पॉलिसी द्वारा सिलेबस फॉर्मेशन हो सही कमिटी रे मते रखि जन अच्छा वेरी गुड आशीर्वाद करन सर नहीं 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 निश्चय निश्चय बहुत बढ़िया अन्यपि अत्र बहवः आचार्यः सन्ति जादवपुर विश्वविद्यालयस्य आचार्यः सन्ति अस्माकं तिरुपति आचार्यः सन्ति लालबहादुर शास्त्री विश्वविद्यालयस्य आचार्यः सन्ति अत्र हरे कृष्ण पटजोशी महोदयः अपि अरे सुन बुद्धेश्वर रणजीत जो थिले किछि दिन सिठि गोटे कोऑर्डिनेटर हां एनसीईआरटी रा गोटे रहंती हमर के मिश्र थिले से जगह रे की अछंती के जानी कोई पर सेठी वर्तमान कृष्णचंद्र त्रिपाठी एबे भी अछंती और कृष्णचंद्र त्रिपाठी तो बहुत पूर्व रु थिले ने एबे तांकर सेंट्रल गवर्नमेंट 65 वर्ष होय छि रिटायरमेंट तो आउ 2 वर्ष तांकर एक्सटेंशन अछि अच्छा वेरी गुड हमरा आ गोटे पड़िबो 7 तारीख तापर अच्छा ठीक है हाउ आगा अग्रसर सप्तम पुरस्त आगामिनी भानुवासरे व्याकरण शास्त्रम और कंप्यूटर इति विषय मोर कृत व्याख्यानम भविष्यति तत्र युवानः विद्वांसः बेलूर मठतः समागमिष्यन्ति रामकृष्ण विश्वविद्यालयतः एव आचार्य राकेश कुमार दास महोदय तेषां मुखारविन्दात् वयम् आधुनिकविज्ञानं श्रोष्यामः इदानीं शान्तिपाठस्य कालः समागतः वयं सर्वे शान्तिपाठं करिष्यामः आचार्य उमाकान्त पण्डा महोदय सन्ति वा मन्ये अन्यत् कुत्र सन्ति अस्तु तर्हि वयं शान्तिपाठं करिष्यामः इदानीं ओम द्यौ शान्तिरन्तरिक्षं शान्तिः पृथिवीः वनस्पतयः शान्तिः शान्तिरेव शान्तिः क्षामा शान्तिः शान्तिः ओम यथा मया तो उक्तम अस्माभिः उक्तम यत् संस्कृतज्ञाः सदा सर्वदा विश्वकल्याणम् इच्छन्ति अतः विश्वकल्याणम् उररीकृत्य इदानीं सामूहिक प्रार्थना भविष्यति सर्वे अनम्यूट कुर्वन्तु कुलदीप जी अनम्यूट करिए हेलो
जय तु भारतम जय तु संस्कृतम जय बहुत लोग।